सर्वत्रावृतता सिद्ध्यर्थम कुलदेवता श्री वासवी कन्यका परमेश्वरी संपूर्ण प्रसाद फल सिद्धि द्वारा समस्त कार्य अनुकूलता सिद्ध्यर्थम एतत्क्षण परिसंभवित सकल पाप कर्म का परिहार द्वारा उत्तरोत्तरावृतता सिद्ध अक्षय तृतीया पूजा प्रयुक्त भूषण प्रकारेण श्री वासवी कन्यका परमेश्वरी फल पंचामृताभिषेक विशेष अलंकार पूजा प्रयुक्त श्री सूक्त प्रयुक्त हवनाक्यम संभविता द्रव्येण संभविता नियमेन संभविता उपचारेण अद्य पूजां च करिष्ये। आवाहन मुद्रां प्रदर्श्य ओम हिरण्यवर्णां ओम वांग आसन असौ प्राणः तनुवामेशः नमस्ते अस्तु मामाहिंसी ये लिंगेशु महाकाले महालक्ष्मी महासरस्वती विमुक्त्यात्मकस्वरूपिणे श्रीवासवी कन्यका परमेश्वरीं ध्यायामि आवाहयामि स्थापयामि पूजयामि हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ध्यायामि ताम् आवह जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं नवरत्नमज सिंहासनं समर्पयामि अश्वपूर्वामृतमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी दिशतां पादारविन्दयोः पाद्यं समर्पयामि आं स्वस्मितां हिरण्यप्राकारामार्द्रां चरन्ति सुप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां ह्योपह्वये श्रियं हस्तयोः अर्घ्यं समर्पयामि चन्द्रां प्रभासानुसागरन्ते श्रियं लोके देवदिष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्तां त्वां वृणे मुखे आचमनमाचमनं समर्पयामि नपयामि स्नानम् आपोहिष्टामयोगुवरातानपूज्येन्द्रनाथन महेरनाय चित्तते योगशिवतमोदकस्य वाणी देहनः चित्ततीर्यमातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वत आभोजनयताचनः अरङ्गमामवो यस्य क्षयाय जिन्वत आभोजनयताचनः मलापकर्षणस्नानं समर्पयामि मलापकर्षणस्नानाभिषेकानन्तरं फलपञ्चामृताभिषेकमहं करिष्ये फलस्य संगते क्षीरेण स्नपयामि आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवावाजस्य संगते क्षीरेण स्नपयामि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवह जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं महाकाली महालक्ष्मी महासरस्वती त्रिमूर्त्यात्मकस्वरूपिणी श्रीवासवी कन्यका परमेश्वर्यै नमः। गोक्षीरस्नानं शुद्धोदकस्नानं समर्पयामि दधिक्रावुन्नो अकारुषं विष्णोरस्य वाजिनः सुरभिनो मुखाकरतु प्रण आयोगुं शितारिषदो दध्ना स्नपयामि दधिक्रावुन्नो अकारुषं विष्णोरस्य वाजिनः सुरभिनो मुखाकरतु प्रण आयोगुं शितारिषदो दध्ना स्नपयामि धनवत्सवितोत्पुना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि। ओम शुक्रमसि ज्योतिरसि तेजोसे देवो वत्सवितोत्पुनः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि। आज्यस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नत्सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुंरजः मधुद्यौरस्तु न पितः मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुना स्नपयामि। मधुस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि। ओं स्वादुः पवस्य दिव्याय जन्मने स्वादुरिन्द्राय सहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुं मदाभ्यः शर्करास्नानं समर्पयामि। ओं स्वादुः पवस्य दिव्याय जन्मने स्वादुरिन्द्राय सहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुं मदाभ्यः शर्करास्नानं समर्पयामि। याः फलनेर्या अपला पुष्पाय अश्च पुष्पिणीः बृहस्पतिप्रसूतास्तान् मुञ्चन्त्वगुम्मसः फलोदकस्नानं च करिष्ये। याः फलनेर्या अपला पुष्पाय अश्च पुष्पिणीः बृहस्पतिप्रसूताय अश्च पुष्पिणीः बृहस्पतिप्रसूतास्तान् मुञ्चन्त्वगुम्मसः फलोदकस्नानं समर्पयामि। फलोदकस्नानाभिषेकानन्तरं ओम
ओम या फलनेर्या फला पुष्पाय अश्च पुष्पिणी बृहस्पति प्रसूतास्तानो मुञ्चन्त्व गुम्मसः फलोदकस्नानं समर्पयामि जातो वनस्पतिस्तव वृक्षोदविल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः वैतुमान् देवजगत्कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्तिं ददातु मे शुक्तिपासाफलान् ज्येष्ठ अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमुज्जिञ्च सर्वान् निर्नुत मे गृह गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीशनीम् ईश्वरीं सर्वभूतानां तामिहोपक्वये स्त्रियं मनसः काममाकोतिं वाचः सत्यमसीमहे पशूनां रूपमण्डलस्य महेश्रे श्रेयतापेशः कर्दमेन प्रजा भूता मयि सम्भवः कर्दमा प्रियं भाषय मे कुले मातरं पद्ममालिनी आपस्रजन्तु स्निग्धानि तिक्लेतव समे गृहे शितदेवीन्मातरं स्वयं वासिय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां विरन्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्करणीं कीर्तिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीर्मणपगामिनीं यस्यां हिरण्यं प्रभूतं गावोरास्वोऽश्वान् विन्देयं पुरुषानहं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीर्लक्ष्मी वरलक्ष्मीश्च प्रसन्न मम सर्वदा वराङ्कुशौपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां वदेहमाम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम चतुर्गृहीतेनाज्यं రుజం పూరయిత్వా ఏకం ద్వే త్రీణి చత్వారే హవ్యవాహం రెండు సార్లు పొంగల్ పెట్టుకో ఒక పూలు పెట్టుకో కొంచెం బిల్వపత్రి పెట్టుకో ఓం హవ్యవాహమభిమాతిషాహం రక్షోహణం ముదనా జిష్టం జ్యోతిష్మంధ్యం దేతిమృత్యే దేవాదురపంతాగ్ని జ్యోతిష్పత్తిదనాయు స్వాహ అగ్నయే శిష్టకృతైదన్న మమ అగ్నయే శిష్టకృతైదన్న మమ ప్రహృత్య చెప్దామండి నీ మొబైల్ లేకపోతే చెప్పేస్తాను చాలు తిరగండి మీరు వద్దని మిమ్మల్ని దంపతులుగా తిరగమని చెప్తేనే ఏమ్మా పడని చేయొచ్చినాం పడని పరిస్థానాలు తీసేసినాంలే అట్టు ఉండాలి. ఆయన మహావం మదోక్షజాయ మహావం నారసింహాయ మహావం అచ్యుతాయ మహావం జనార్దనాయ महालक्ष्मी महासरस्वती वासवी कन्यका परमेश्वर्यै नमः।
मङ्गलनीराजनं दर्शयामि ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपान् पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते संवत्सरो वा अपामायतनम् आयतनवान् भवते यत्संवत्सरस्यायतनं वेद आयतनवान् भवते आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद य ओप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसख्य साहिने नमो वयं वै श्रवणाय कुर्मः समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः यो वेदादो स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य वेदोक्तमन्त्रपुष्पं समर्पयामि अग्निमीले पुरोहितं यज्ञस्य देवमुट्टिजं योपचार मानसोपचार षोडशोपचार यस्य स्मृत्याचरणम् अनेन अक्षय तृतीया पूजा प्रयुक्त प्रातःकाल दीपाराधनेन महालक्ष्मी प्रीत्यर्थम् आचरित महालक्ष्मी होमेन भगवान् सर्वश्री वासवी कन्यका परमेश्वरी देवता सुप्रीता सुप्रसन्ना वरदा भवन्तु कुङ्कुमनेन लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेवनितां लोकैकदीपं त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीर्लक्ष्मी वरलक्ष्मीश्च प्रसन्न मम सर्वदा वराङ्कुशौपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाम्बां जगदीश्वरीं तां